षष्ठायां कैलाससंहितायाम् अथ 12 श्रीब्राह्मण्योवाच। साधु साधु महाभाग वामदेव मुनीश्वरा तत्त्वमतीव शिवे भक्तः शिवज्ञानवताम्बरः त्वया त्वविदितं किञ्चित् सान्नस्ति लोकेषु कुत्रचित् तथापि तव वक्ष्यामि लोकानुग्रहकारिणः। लोकेऽस्मिन् पश्चवः सर्वे नानाशास्त्रविमोहिताः विच्यता परमेशस्य माययाति विचित्रया न जानन्ति परं साक्षात् प्रणवार्थं महेश्वरं सगुणं निर्गुणं ब्रह्मा त्रिदेव जनकं परं दक्षिणं बाहुमुद्धत्य शपथं ब्रवीमि ते सत्यं सत्यं पुनः सत्यं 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 पुनः पुनः प्रणवार्थं शिवः साक्षात् प्रधानयेन प्रकीर्तितः श्रुतिषु स्मृतिशास्त्रेषु पुराणेष्वागमेषु च यतो वाचो निवर्तन्ते अप्राय मनसा सह आनन्दं यस्य वै विद्न बिभेति कुतश्चन यस्माज्जगदिदं सर्वं विधिविश्वमन्त्रपूर्वकं सह भूतेन्द्रियग्रामे प्रथम सम्प्रसूयते न सम्प्रसूयते यो वै कुतश्चन कदाचन यस्मिन् भासते विद्युत् न सूर्ययो न चन्द्रमा यस्य भासा विभाति तज्जगत्सर्वं समन्ततः सर्वैश्वर्येण सम्पन्नो नाम्ना सर्वेश्वरः स्वयं यो मयि मुमुक्षुभिर्ध्येयः शम्भुराकाशमध्यगः सर्वव्यापी प्रकाशात्मा भासरूपो हि चिन्मयः यस्य पुंसां पराशक्तिर्भावगम्या मनोहरा निर्गुणा स्वगुणैरेव निगूढा निष्कला शिवा तदीयं त्रिविधं रूपं स्थूलं सूक्ष्मं परं ततः ध्येयं मुमुक्षुभिर्नित्यं क्रमतो योगिभिर्मुने निष्कलः सर्वदेवानामधिदेवः सनातनः ज्ञानक्रियास्वभावो यः परमात्मेति गीयते तस्य देवाधिदेवस्य मूर्तितः साक्षात् सदाशिवः पञ्चमन्त्रतनुर्देवः कलापञ्चकविग्रहः शुद्धस्फटिकसङ्काशः प्रसन्नः शीतलयुधिः पञ्चवक्त्रो दशभुजस्त्रिपञ्चनयनः प्रभु ईशानमुकुटोपेतः पुरुषास्यः पुरातनः अघोरहृदयो वामदेवागृहप्रदेशवान् सत्यपादश्च तन्मूर्तिः साक्षात् सकलनिष्कलः सर्वज्ञत्वादेशटशक्ति षडङ्गीकृतविग्रहः शब्दादिशक्तिस्फुरित हृत्पङ्कजविराजितः स्वशक्तया वामभागे तु मनोमन्या विभूषितः मन्त्रादिषड्विधार्थानां नामार्थोपन्यां समार्गतः समाष्टिव्यष्टिभावार्थं वक्ष्यामि प्रणवात्मकम् उपदेशक्रमोहादौ वक्तव्यः श्रूयमयं
चातुर्वर्ण्यं हि लोके अस्मिन् प्रसिद्धं मानुषे मुने त्रैवर्णिकानामेवात्र श्रुत्या चारसमन्वयः शुश्रूषामात्रसारा हि शूद्रा श्रुतिबहिष्कृताः त्रैवर्णिकानां सर्वेषां स्वस्वाश्रमरतात्मनां श्रुतिस्मृत्युदितो धर्मे अनुष्ठेयो नापरः क्वचित् श्रुतिसमृत्युदितं कर्म कुर्वन् सिद्धिमवाप्स्यति इत्युक्तं परमेशेन वेदमार्गप्रदर्शिना वर्णाश्रमाचारपुण्यैरभ्यश्च परमेश्वरं तत्सायुज्यं गता सर्वे बहवो मुनिसत्तमाः ब्रह्मचर्येण मुनयो देवा यज्ञक्रियाद्वना पितरा प्रजया तृप्ता इति हि श्रुतिरब्रवीत् एवं ऋणत्रयान्मुक्तो वानप्रस्थाश्रमं गतः शीतोष्णसुखदुःखादि सहिष्णुर्विजितेन्द्रियः तपस्वी विजिताहारो यमाद्यं योगमभ्यसेत् यथा दृढतरा बुद्धिर्विचाल्या भवेत् तथा एवं क्रमेण शुद्धात्मा सर्वकर्माणि विन्यसेत् संन्यस्य सर्वकर्माणि ज्ञानपूजापरो भवेत् सा हि साक्षाच्छैवक्येन जीवन्मुक्तिफलप्रदा सर्वोत्तमा हि विज्ञेया निर्विकारा यतात्मनां तत्प्रकारमहं वक्षे लोकानुग्रहकाम्यया तव स्नेहान् महाप्रज्ञा सावधानतया शृणु सर्वशास्त्रार्थतत्त्वज्ञं वेदान्तज्ञानपारगम् आचार्यमुपगच्छेत्स यतिर्मतां तत्समीपमुपव्रज्य यथा विधिः विचक्षणः दीर्घदण्डप्रणामाद्यस्तोषा ये ध्यानतः सुधी यो गुरुः स शिवः प्रोक्तो यः शिवः स गुरुः स्मृतः इति निश्चित्य मनसा स्वविचारं निवेदयेत् कृतनित्यक्रियासुधीः गुरुमाह्युःविधिना नन्दीशार्दं समारभेत विश्ववेदेवा सुसज्ञावनतः प्रकीर्तिताः देवश्राद्धे ब्रह्मविष्णुमहेशाः कथिताश्रयः ऋषिश्राद्धे तु सम्प्रोक्ता देवश्चेत्रमनुष्यजाः देवाश्रदे तु वसुरुद्धादित्याः सम्प्रकीर्तिताः चत्वारो मानुषराद्धे सनकाद्या मुनीश्वराः भूताश्रदे पञ्चमहाभूतानि च ततः परं चतुरादीन्द्रियग्रामो भूतग्रामाश्चतुर्विधः पित्रादे पिता तस्य पिता तस्य पितात्रयः मातृश्राद्धे मातृपित्रामहौ च पति प्रपितामही आत्मश्राद्धे तु चत्वार आत्मपितृपितामहौ
प्रपितामहो प्रपितामहनाम च सपत्नीकाः प्रकीर्तिताः माता महात्मकश्राद्धेश्रयो त्रयो माता महादयः प्रतिश्राद्धं ब्राह्मणा युगं कृत्वोपकल्पिताम् आयुः पदौ प्रक्षाल्य स्वयमाचम्य यत्नतः समस्तसम्पत्समवाविहित्वः समुत्थिता पत्कुलधूमकेतवः अपार संसार समुद्र सेतवः पुनन्तु मां ब्रह्मणपादरेणवः आपादधनत्वन्तः महस्रभावनः समीहितार्थार्पणकामधेनवः समस्ततीर्थाम्बु पवित्रमूर्तयो रक्षन्तु मां ब्रह्मणपादपांसपासंवः इति जप्त्वा नमस्कृत्य साष्टाङ्गं भुवि दण्डवत् स्थित्वा तु प्राङ्मुखः शम्भो पादाम्बुजयुगलं स्मरन् सपवित्रकरः शुद्धः उपवीति दृढासनः प्राणायामन्त्रयं कुर्याश्चत्वा तीयादिकं पुनः मत्सन्न्यासाङ्गभूतं यदिष्वेदेवादिकं तथा श्रद्धामष्टविधं माता महान्तं पार्वणे वै विधानेन करिष्यामि युष्मदाज्ञापुरःसरम् एवं विधाय सङ्कल्पं दर्भानुत्तरतत्यजेत उपस्यपृशयाप उत्थाय वरणक्रममारभेत पवित्रपाणिः संस्पृश्य वाणीं ब्राह्मणयोर्वदेत विश्वे देवार्थ इत्यादि भवत्वायं क्षणम् इत्यपि प्रसादनीय इत्यन्तं सर्वत्रयं विधिक्रमः एवं साम्प्य वरं मण्डलानि प्रकल्पयेत उदगारभ्य दशः च कृत्वार्तभ्यर्चनमक्षते तेषु क्रमेण संस्थाप्य ब्राह्मणान् पादयो पुनः विश्वे देवा दिनामानि संसम्बोध्यनुमच्चरेत इदं वः पादमिति सकुश पुष्पाक्षतोदकैः पाद्यं दत्त्वा स्वयमपि क्षालिताङ्गद्रिरुदमुखः आचम्य युगम क्लृप्तां स्थानास्नेषु प्रवेश्य च विश्वे देव स्वरूपस्य ब्राह्मणस्येदमासनम् इति दर्भासनं दत्त्वा दर्भपाणिः स्वयं स्थितः अस्मिन्नादिमुखश्राद्धे विश्वे देवार्थ इत्यपि भवत्यां शन इत्युक्त्वा क्रियतामिति संवदेत प्राप्नुतामिति सम्प्रोच्य भवन्ताविति संवदेत वदेतां प्राप्नुयावेति तौ च ब्रह्मणपुङ्गवौ
सम्पूर्णमस्तु सकलसिद्धिरस्त्वति तां प्रति भवन्तोऽनुग्रहन्त्वति प्रार्थये द्विज पुंगवान् ततः शुद्ध कदल्यादि पात्रेषु क्षालितेषु च अन्नाधिभोज्यद्रव्याणि दत्त्वा गर्भपृथक् परिस्तीर्य स्वयं तत्र परिशिष्योदकेन च हस्ताभ्यामवलम्ब्यात् पात्रं प्रत्येकमादरात् पृथिवीते पात्रमित्यादि कृत्वा तत्र व्यवस्थितान् देवादिश्य चतुर्थान् नुद्याक्षतसंयुतान् उदगृहीत्वा स्वाहेत देवार्थेनं यजेत् पुनः नाममेति वदेदन्ते सर्वत्रायं विधिक्रमः यत्पादपद्मस्मरणराध्यस्य नामजपादपि यूयं कर्म भवेत् पूर्णं त्वं वन्दे साम्बमीश्वरम् इति जप्त्वा ततो ब्रूयान्मया कृतमिदं पुनः नन्दीमुखश्राद्धमिति यथोक्तः च वदे ततः अस्तित्वति ब्रूतेति च तां प्रसाद्य द्विजपुंगवान् विसृज स्वकरस्थोदं प्रणम्य भुवि दण्डवत् उत्थाय च ततो ब्रूयाद् मृतं भवतु द्विजान् पार्थये च परं प्रीत्या कृताञ्जलिरुदार्द्रधि श्रीरुद्रं चमकं सूक्तं पौरुषं च यथाविधि चित्ते सदा शिवं ध्यात्वा जपेद ब्रह्माणि पञ्च च भोजनान्ते रुद्रसूक्तं क्षमाप्य द्विजान् पुनः तन्मन्त्रे च ततो दत्तादुत्तरापोषणं पुरः प्रक्षालिताङ्घ्रिराचम्य पिण्डस्थानं व्रजेततः आसीनः पाङ्मुक्तो मौनी प्राणायाममन्त्रयं चरेत् नान्दीमुखोत्तश्राद्धाङ्गं करिष्ये पिण्डदानकम् इति संकल्प दक्षाधि समारभ्योदकान्तिकं नवरेखा समालिख्य प्राग्द्वादशः क्रमात् संसतीर्य दर्भान् दक्षादिदेवांस्थितान् पञ्चकं तूष्णीं दधाक्षाक्षतोदं त्रिषु स्थानेषु चक्रमात् स्थानेष्वन्येषु मातृषु मार्जयं यस्तास्ततः परम् अत्रेति पितरः पञ्चात् साक्षात् तोदं समर्च्य च दधात् ततः क्रमेणैव देवादिस्थानपञ्चके तद्देवादीनां नामानि
पिण्डयन्त्रं तथो दत्तात् प्रत्येकं स्थानपञ्चके स्वगृहोक्तेन मार्गेण दत्यात् पिण्डान् पृथक् पृथक् दत्तादिदं साक्षतं च पितृसाद्गुणहेतवे ध्यायेत् सदा शिवं देवं हृदयां भोज्यमध्यतः यत्पादपद्मस्मरणादिते श्लोकं पठन् पुनः नमः श्रीकृत्य ब्रह्मणेभ्यो दक्षिणां च स्वशक्तितः दत्त्वा क्षमाप्यय च तान् विसर्ज्य च ततः क्रमात् पिण्डानुत्सृज्य गोग्रासं दधान्यै चेज्जले क्षिपेत् पुण्याहवाचनं कृत्वा भुज्येत स्वजनैः सह अन्ये तु प्रातरुत्थाय कृतनित्याक्रियः सुधीः उपोष्य क्षौरकर्मादि कषोपस्थविवर्जितं केशश्मुश्रनखानेव कर्मावधिः विसृज्य च समष्टिकेशान् विधिवत्कारयित्वा विधानतः स्नात्वा धौतपटः शुद्धौ द्विचारम्याथ वाग्यतः भस्मसन्धार्य विधिना कृत्वा पुण्याहवाचनं तेन सम्प्रोक्ष्य सम्प्राप्य शुद्धदेहान् स्वभावतः होमद्रव्यार्थमाचर्य दक्षिणार्थं विहाय च द्रव्यजातं महेशाय द्विजेभ्यश्च विशेषतः भक्तेभ्यश्च प्रदायाथ शिवाय गुरुरूपिणे वस्त्रादि दक्षिणा दत्त्वा प्राणम्य भुवि दण्डवत् दौरकौपीनवसं दण्डाद्यं क्षालितं भुवि आदाय होमद्रव्याणि समिद्धादिनि च क्रमात् समुद्रतीरे नद्यां वा पर्वते वा शिवालये अरण्ये चापि कोष्ठे वा विचार्य स्थानमुत्तमं स्थित्वा आचम्य ततः पूर्वं कृत्वा मानसमज्जरीं ब्रह्मोंकारसंहितं नामो ब्रह्मण इत्यपि जपित्वा त्रिस्ततो ब्रूयादग्निमीले पुरोहितम् अथ महाव्रतमिति अग्निर्वै देवनामतः तथैतस्य सामान्यान् नैमिषे त्वोर्जेत्वावेति तत अग्न आयाहि पीतये शनौ देवीरभीष्टये पञ्चात् प्रोच्य मयसत् जभनलगैः सह सम्मितं च ततः पञ्च संवत्सरम्यं ततः समाम्नातः अथ शिक्षां वदेत् पुनः अथातो धर्म जिज्ञासेत्युच्चार्य पुनर्जसा अथातो ब्रह्म जिज्ञासा देवादीनपि संजपेत् ब्रह्मणामृतं सूर्य च
सोमं चैव प्रजापतिम् आत्मानमन्तरात्मनं ज्ञानात्मानमतः परं परमात्मानपि च प्रणवाद्यं नमोऽन्तकं चतुर्थन्तं जपित्वाथ सक्तुमुष्टिं प्रगृह्य च प्राश्ययातः प्रणवेनैव द्विराचम्याथ संस्पृशेत माभिमन्त्रं वक्ष्यमाणं प्रणवाध्यान् मुक्तकान् आत्मानमन्तरात्मानं ज्ञानात्मानं परपुनः आत्मानं च समुच्चार्य प्रजापतिमतः परं स्वाहान्तान् प्रजपेत् पश्चात्पयोद्धृतं पृथक् त्रिवारं प्रणवेनैव पश्चाच्चम्यः द्विधा पुनः प्रागास्यः उपविश्याथ दृढचित्तः स्थितिरासनः यथोक्ते विधिनां सम्यक् प्राणायामत्रयच्छरेत् इति श्री शिवमहापुराणे षष्ठायां कैलाससंहितायां